गुरुर्विष्णु गुरुर्देवो ब्रह्म तस्मै श्री गुरुवे नमः। शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं शिवो नामरूपाभ्यां यादेवे सर्वं ज्येष्ठेषां कुतस्तेषां पराभवः एषा वन्दे वर्ष्यामोर्वेस्थो जनार्दनः। सत्यम् ओम नत्सविद्रवरेण्यं भर्गो देवस्य धूमेन योजनः प्रचोदयात् भवद्यो दीर्घं ब्रह्मणे भवस्वराहं నమానండి అందరూ కూడా నమస్కారం చేసుకుని చెప్పండి. అస్మాకం सहकुटुम्बानां शुभाधन्य सुमेशोभने मुहूर्ते श्रीमहाविष्णुराज्ञयां प्रवर्तमानस्याद्य ब्रह्मणः प्रतीकप्रार्थे श्वेतवराहविमे वैवस्वतमन्वन्तरे कलियुगे प्रथमवादे जम्बोद्गुरे भरतवर्षे मृगण्डे मेलवर्धक्षदिग्भागे श्रीशैलस्य वायुव्यप्रदेशे कृष्णावदावरीयोर्मध्यदेशे भगवते श्री भोजमाम्बादिवीजननगरे भवद्गुणवर्तमानमयानहारगजाम्रमाणे प्रभवादिशुभद्राणां मध्ये वर्तमान सुदीर्घोधरा श्री महाकाली महालक्ष्मी महासरस्वती ललिता महाभट्टारिका दुर्गा वारंबिका त्रिमूर्ति स्वरूपिणी श्री पोचम्ब देवता प्रीत्यर्थम अशेषमानस्य गोत्रोद्भवस्य वशिष्ठगोत्रोद्भवस्य सत्यनारायण राजुना अत्र गायत्री सावित्री रत्नखचितहेमसिंहासनं समर्पयामि नमः। पादयोः वाद्यं समर्पयामि नमः। स्तौः अर्घ्यं समर्पयामि नमः। हस्तयोः हृदयतवाय नमः, मोक्षयाय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, भूपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमः। ओम अंटू पूजयेयंడి. गंगायै नमः, विष्णुपाद संबोधाय नरेन्द्रतनयाय नमः, गजमंडल गाविन्ये नगरात्मजः तारकाय दुर्दयकराय नमः, मदाकारसलिलाय नमः, लीलालिङ्गितप्रभदाय नमः, लीलाद्विगाय नमः, ओम संगदाघः अघसमन्ये नमः, भीदहर्त्रे नमः, कर्कमोर्धौराकृतामात्रे नमः, जम्बूद्वीपहारण्ये नमः, भगवत्ये नमः, विष्णुमात्रे नमः, सिद्धाय नमः, रम्याय नमः, भद्रताय नमः। सिंहासनर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं स्नपयामि आभूतिष्ठयोगमस्ताश्वरस्रोमपक्षयम् त्वं दतिक्रावण्णागायजं मृत्युरक्षस्यपादिनः अवकाकृतप्रणयोगं ददारिजम् दतिक्रावण्णागायजं ज्योतिरसि तेजोसि देवो वत्सृतोत्प्रान्तक्षत्रेण पवित्रेण वसो सूर्यसरश्मिभिः पातालतायते मधुक्षरन्दसिन्धवः माभीर्नष्टभूरि मधुरक्तमतोषसि मधुमत्पाभिरगुम्रजः मधुज्योतिस्तुना मधुमावो मधुवनस्पतिर्मधुमागोश्च सूर्यः माभिर्गावो भवन्तु नः मधुष्णवासमयामि जन्मने स्वादुन्द्राय स्वावेतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागोदाभ्यः मधुनाष्टामया भवस्तानभूतेर्यातना मयरनादिदक्षते योऽवस्य वतमोनसस्तस्य भाजयते हनः श्रीरिवमातरः तस्मादङ्गमामवो यस्य क्षयाय जन्मधा आपोधमयदातरः। ओम नमस्ते रुद्रमञ्जमभूतातविसत्
ते नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः ईशश्चवतमा शिवं बभूव ते तनुः शिवा सर्व्यायातवतया नो रुद्रमृडया ते रुद्र शिवा तनोरघोर पापगाचली अनुस्तनुवासन्तमया गिरिसन्ताभिजागसि गिरिजन्तास्ते दिवस्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसेः पुरुषं जगतो शिवेन वसदात्वा गिरिशाद्यावता नः सर्वमिज्जगत यक्ष्मगो सुमना असतो द्यवोदति भक्ता प्रथमो देव्योऽभिषगो गुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्याः सव्यस्ताम्र अरुणभुतमभ्रस्सुमङ्गला ये चेमागो रुद्राभितो दिक्षुस्त्रिताः सहस्रशो वैशाखो हेडयीमहे सव्यावतत्पचनीलग्रीवो विलायिता उदैनं गोपा अदृशन्नदृशन्नुदहार्यः तैनं विश्वभूतानि सदिष्ट मुनयादिनः अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधोये अस्य सत्त्वानो हन्तेभ्यो करन्नवः च धन्वनस्त्वमभयोरार्त्रियोज्या यदेस्तरिषवपराता भगवो धनुस्त्वगो सहस्राक्षशते सुधे यशल्यानां मुखा शिवो न सुवना भवा चुन्दनः कपर्दिनापि शिल्यो बाणवागोवता सन्नस्ते तव आमुरस्य निसङ्गरी याते हेतुर्मेढष्टमहस्ते बभूवते धनुः अस्मान् विश्वतस्मयज्मया परिभुजा नमस्ते अस्त्वायुधायानातताय तृष्णवे उपाभ्यामुदते नमो भावभ्यान् तव दण्डने परिते धन्वनो हेतिरस्मान् वृणक्त विश्वतः विसरिस्तवारे अस्मन् निधेहितौ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्नि कालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः हिरण्यवाहवे सेनान्य पिताञ्चपतये नमः नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमः पिञ्जराजन्तिसेवदेपतीनां पतये नमो नमो बभ्रुताय दिव्यादिनेन्नाना पतये नमो नमो वपञ्चये चै जगतां पतये नमो नमो रुद्राय तदाभिने चैत्राणां पतये नमो सोदाय अञ्चाय वनानां पतये नमो नमो प्रवजितायस्तपतये रुक्यानां पतये नमो नमो मन्त्रदेवानिजर्यज्ञानां पतये नमो नमो भवन्तये वारिवस्कुटायोधरीणां पतये नमो पूज्येद्गोदाय क्रन्दयते पत्रीणां पतये नमो नमः कृष्णवेतयदावते सत्पणां पतये नमः नमः सहमानाय व्याधिन व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन युषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेदवे परिचरायारण्यानां पतये नमो नमः सृकाभिभ्यो दिघागोसद्भ्यमुष्णदां पतये नमो नमो सिमद्भ्यो नक्तञ्चलभ्यो प्रकृन्तानां पतये नमो नमः उष्णीचिने गिरिचराय कुलुञ्चानां पतये नमो नमः युषमद्भ्यो धन्वाभिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसुदद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः व्याजनीभ्यो विद्यन्तेभ्यश्च वो नमो नमो विनो नमो नतिभ्यो नतेभ्यश्च वो नमो नमो नतेभ्यो तदवदिभ्यश्च वो नमो नमः सेनाभ्य सेनानिभ्यश्च वो नमो नमः क्षेत्रभ्य सङ्गहेतुभ्यश्च वो नमो नमः तक्षभ्यो
సదకారేభ్యశ్చ వో నమో నమః కులాలేభ్య కర్మాలేభ్యశ్చ వో నమో నమః పుణ్యేభ్యో నిసాదేభ్యశ్చ వో నమో నమో విషగుభ్యో జన్మగుభ్యశ్చ వో నమో నమో బృహస్పతిభ్యశ్చ వో నమో నమస్వాభ్యస్వపరిభ్యశ్చ వో నమః नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कपर्दिने च व्यक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो दिशाय विशिष्टाय च नमो मेषष्टभाय देशपते च नमो हस्वाय च वामनाय च नमो बृहदे च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्रयाय च प्रथमाय च नमः वासवे च अजराय च नमः शीघ्रयाय च शीघ्राय च नमः पूर्याय च वत्सन्याय च नमः स्रोतस्याय च द्वीप्याय च ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय परजाय च नमो मध्यमाय मगल्भाय च नमो जगम्याय च बुद्धियाय च नमः स्तोभ्याय च प्रतिदर्याय नमो याम्याय च जेम्याय च नमो वर्वर्याय च कल्याय च नमः स्रोत्याय च असम्याय च नमो भन्याय च गत्याय च नमः श्रवाय च कृताय च नमो अजुजेनाय च आचुराय च नमः चोराय च दामन्दिरे च नमो वर्धिने च वडूधे च नमो बिल्मिने च कवचने च नमः श्रुताय च सुतधेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो कृष्णवे च प्रमुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च श्रुतिमते च नमस्तीक्ष्णे च वेचायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च लीप्याय च नमः सूर्याय च सरस्याय च नमो नाट्याय च वैसन्ताय च नमः कूप्याय च पत्याय च नमो वश्याय च वश्याय च नमो मेघ्याय च विद्युत्याय च नमः इन्द्रियाय च कप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तवाय च नमो भगुरमानाय विघ्नते नमाकिलते तत्तिरते नमो भक्तिरकेभ्यो देव सुन्दरेभ्यो नमो भक्तिनकेभ्यो नमो विचन्दतेभ्यो नमानिरतेभ्यो नमामि स्वस्तेभ्यः रामेऽन्त्यस्फुटनित्रमेललोहितां येषां गुरुधारमेषां पदो हेमाणो येषां किञ्चनामसो यातो रुद्रशिवादनो शिवाभिस्वागभेषति शिवारुद्रस्यभेषति भयानो रजेवधे शिवानं वक्तय तवसे कवज्ञे कयश्रीराय नमदामि देवते भारत्सप्तभिपदे जविष्पदे विश्वं कृष्णं ध्यामे एतावन्दस्य पूजागं दत्तमिदारत्र विभस्ते जागं सहस्रयोधनेव धर्माणि धर्मसे रुद्रेभ्यो देवमहे सुगं जगज्जवर्धनं सुरवारुकमिव वन्दनान् मृत्युमृत्ये इमामृता यो रुद्रोऽग्नो येन च एव जलेषु रुद्रा विश्वावपनाधिवे तस्मै रुद्राय नमोऽस्तु नमस्ते यद्वशुरम्भायो विश्वस्य क्षयनिवेशस्य स्वामयीशो मातमे धनोच्च मे धर्म च मे वदमे तमे परोगं मे विद्युच्च मे दरिद्रं च मे और्भिद्यं च मे रहिश्च मे राजश्च मे प्रत्यं च मे वृत्तिश्च मे विरुध मे भूष मे बहुष मे भूषश्च मे पौर्णं च मे पौर्णमगं तस्यधारं रामरङ्गये दक्षिण्यभवेदोममामाद्याम् अस्तिनारप्रभो देवेव स्वयते मा देवे जगदां दोस्तिलां हिरण्यभ्रागागमक्रां ज्वलं चेन्द्रष्टां चक्पयन्ते रामकरुणामामयस्मये सजोः प्रमादां यददाद्भं चेन्द्रियं लहोडेदेव जुष्टावदारां गणेवेन्द्रनवमध्ये लक्ष्मीन्द्रस्यनां रामणे आदित्यवग्ने नवदोरिजानो वनस्पतित्वं वृक्षोरबिम्बः सत्यवदानन्दमायान्तरायान्तराय लक्ष्मी देवदुरहङ्गेतिज्यवन्नस्तः प्रादुर्भवतो अस्मि हास्ये अस्मिन् देशमुद्धेन्दमादमे रामलाञ्जेता लक्ष्मीनादगाम्यो भोगां यजः सत्यमेन प्रिया भवता मयि सम्पवर्तमानं माधवे कुले माधवं भद्ममानरे माधवसिंहज्ञानि क्रीडोदमे क्रीडे माधवं प्रियं माधवे कुले आश्रां मुच्चरणे मुक्तिं सुवर्णामेव मादरी राम जगन्नाथ
పూర్ణాలకు ఒక అరగంట సమయం ఉందండి కాబట్టి తీసుకుని రండి. ఒక అరగంట వెయిట్. ఈ అమ్మవారి విశిష్టత విషయాలు రోజులు కాదు, 11, 9, 5 రోజుల్లో మీ పని ఏ పని అయిపోతుంది. అంత విశిష్టత అమ్మవారు. ఇప్పుడు దయచేసి ప్రతి ఒక్కరు కూడా చూసి ఉల్లుమార్ పక్కన అమ్మవారి గుడి అనేది వచ్చి దర్శనం చేసుకుని దాన్ని పెట్టుకెళ్ళాలి.